स्वागतं तत्र भवतां सर्वेषां संस्कृतसुधिसमुपासकानां बन्धवः। अहं राजेशजोशी अस्मि। भवतां सर्वेषां कृते संस्कृतसम्भाषणस्य सरलतम विधिं नीत्वा अत्र उपस्थितोऽस्मि। 15 कालांशात्मकः अस्मिन् पाठ्यक्रमे अहं विश्वासपूर्वकं कथयामि यत् अनेन माध्यमेन भवान् यदि संस्कृतं ज्ञातुम् इच्छति, भवान् यदि संस्कृतं वक्तुम् इच्छति, संस्कृतस्य काठिन्यं सरलीकर्तुम् इच्छति, तर्हि अनेन माध्यमेन भवान् धाराप्रवाहेन संस्कृतं वक्तुं समर्थः भविष्यति। संस्कृतधाराप्रवाहवाचनं विना, संस्कृतस्य लेखनं विना संस्कृतभाषायां गति नैव भविष्यति। अतः अतिश्रद्धापूर्वकं यदा अहं समयः ददामि तदा भवान् वदतु। यदा लेखनकार्य आगच्छति तदा प्रतिदिनं स्वपुस्तिकां लेखनं नीत्वा लिखतु। एवं प्रतिदिनं अर्धहोरात्मकं केवल आधा घण्टा अभ्यासमाध्यमेन सरलसंस्कृतसम्भाषणं कर्तुं भविष्यामः। वयं सर्वे सम्यक्। श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः, भगवान् कृष्णेन उक्तं भगवद्गीतायाम्। अतः संस्कृते श्रद्धा आवश्यकी अस्ति। अतः सरलमाध्यमेन वयं सम्भाषणस्य निर्धारितन्यूनतमं पाठ्यक्रमं नीत्वा अत्र अभ्यासं कुर्यामः। सम्यक् चित्रं दृष्ट्वा वदतु सर्वे। सर्वप्रथमं फलके चित्रमस्ति। अध्यापकः पृच्छति। प्रथमचित्रे अध्यापकः पृच्छति। अध्यापकः कथयति यत् मम नाम सुरेशः। अहं तु राजेशः अस्मि। अहं कथयामि मम नाम राजेशः। तर्हि अध्यापकः पृच्छति भवतः नाम किम्? भवतः नाम किम्? द्वितीयचित्रे अध्यापकः कामपि छात्रां लक्ष्यीकृत्य कथयति भवत्याः नाम किम्? पुल्लिङ्गशब्दस्य कृते भवतः, स्त्रीलिङ्गशब्दस्य कृते भवत्याः एवं। भवतः नाम किं? भवत्याः नाम किं? तर्हि छात्रः किं कथयति? मम नाम रामः। छात्रः किं कथयति? मम नाम लता। अनेन माध्यमेन सर्वे भवन्तु, सर्वे वदतु तावत्। वदन्तु किं? मम नाम राजेशः। भवतः नाम किं? सम्यक्। यदि सुरेश, महेश, गणेश कः अपि अस्ति वदतु तावत्। मम नाम एवमेवमेव। सम्यक्। अग्रे चलामः। वयं द्वितीयचित्रमस्ति अत्र। पश्यतु अत्र अस्मिन् प्रथमचित्रे एषः कथयति भवतः नाम किम्? द्वितीयचित्रं लक्ष्यीकृत्य कथयति भवतः नाम किम्? सः किं कथयति? मम नाम कृष्णः। अतः अस्मिन् प्रथमसम्भाषणस्य सरलतम अस्मिन् विधौ नामपरिचयः। भवतः नाम किं? मम नाम एवमेवं। भवतः नाम किं? भवत्याः नाम किम्? एवं वयं सर्वे पृच्छामि। प्रायः वयं पृच्छामः। अहं पृच्छामि, वयं पृच्छामः, प्रायः पृच्छामः सर्वे वयं। मम नाम एवं। भवतः नाम किं? भवत्याः नाम किम्? एवं। पश्यतु अत्र एषा पृच्छति भवत्याः नाम किम्? सा कथयति मम नाम राधा।
पुनः चित्रं दृष्ट्वा वयं लिखामः। अहं कथयामि यत् सर्वे भवन्तः लिखन्तु एतस्य उत्तरं लिखतु। भवतः नाम किं? लिखन्तु। सर्वे लिखन्तु, एकस्य कृते लिखतु। भवतः नाम किं? लिखतु तावत्। मम नाम एवमेवं। भवत्याः नाम किं? मम नाम राधा, सुकन्या, हीरा, लीना एवं। स्वपुस्तिकां नीत्वा लिखतु। सम्यक्? एवं लिखित अभिव्यक्ति, मौखिक अभिव्यक्ति, वाचिक अभिव्यक्ति भविष्यति। स्वपुस्तकं नीत्वा बहु आवश्यकी अस्ति। अग्रे चलामः। अस्मिन् चित्रे 6 चित्राणि सन्ति। अत्र कति चित्राणि सन्ति? 7 चित्राणि। मध्ये एकः पुरुषः कथयति बालकः। एकतः बालकः, अपरतः वृद्धः। देखिए, एषः सः। अस्मिन् चित्रे वयम् एषः सः। आङ्ग्लभाषायाम् एतत् कृते दिस् देट्, यः वः। संस्कृते एषः सः। तर्हि यत् पार्श्वे भवति तत्कृते एषः, यः अथवा या अथवा यत् दूरी भवति तत्कृते सः। एवं सः, सा, तत्। यत् पार्श्वे भवति एषः, एषा, एतत्। प्रथमः वयं पुल्लिङ्गशब्दस्य अभ्यासः कुर्मः। मध्ये पुरुषः कथयति एषः बालकः, एषः बालकः। उदाहरणं दृष्ट्वा कथयतु, वदतु। सः वृद्धः। सः कः अस्ति? सः वृद्धः अस्ति। एषः कः अस्ति? एषः बालकः अस्ति। सम्यक्? पार्श्वे अस्ति तस्य कृते एषः। दूरी वर्तते, दूरी भवति तस्य कृते सः। सम्यक्? एषः सः, यः वः। चित्रं दृष्ट्वा वदतु तावत्। द्वितीयचित्रं दृष्ट्वा वदतु। तत् द्वितीयचित्रस्य नीचे किं लिखितमस्ति? गणेशः। वदतु तावत्। प्रथमं वदतु, पुनः लिखतु। प्रथमवाचिकाभिव्यक्ति, पुनः लिखिताभिव्यक्ति। एषः गणेशः। एषः कः? एषः गणेशः। मया सह वदतु। एषः कः? एषः गणेशः। पुनः सः कः? सः कः? सः गोविन्दः। द्वितीयचित्रं दृष्ट्वा वदतु। एषः गणेशः, सः गोविन्दः। पुनः तृतीयचित्रं दृष्ट्वा वदतु तावत्। एषः कः अस्ति? आरक्षकः। आरक्षक इति चौकीदार। एषः आरक्षकः। सः कः? सः सैनिकः। सः कः अस्ति? सः सैनिकः अस्ति। पुनः चित्रं दृष्ट्वा पुनः कथयामः वयं। प्रथमचित्रम्। एषः कः? एषः एकः बालकः। सः कः? सः एकः वृद्धः। पुनः द्वितीयचित्रम्। एषः कः? एषः गणेशः। यदि व्यक्तिवाचक संज्ञा तर्हि एक शब्दस्य संख्यावाचक शब्दस्य आवश्यकता नास्ति।
परन्तु यदि जातिवाचक संज्ञा अस्ति तर्हि संख्यावाचक शब्द प्रयोग कर्तुं एषः कः अस्ति? एषः आरक्षकः। एषः एकः आरक्षकः। सः कः? सः एकः सैनिकः, सिपाही। सः एकः सैनिकः। तर्हि अस्मिन् चित्रे एषः सः अनयोः शब्दयोः प्रयोगः वयं कुर्मः। अभ्यासः करिष्यामः वारं वारम्। अनभ्यासे विषम विद्या, अतः वारं वारम् अभ्यासेन पुनः अग्रे चलामः। पश्यतु अत्र भवान् इतः पूर्वं वयम् एष सः, अस्मिन् चित्रे एषा सा, वही स्थिति है। यह वह, पुल्लिंग में एषः सः, स्त्रीलिंग में एषा सा। देखिए, संस्कृत भाषा का बहुत बड़ा वैभव है। देखेंगे, जब संस्कृत संभाषण करते हैं तो हम संस्कृत में ही बोलने का अभ्यास करेंगे। आप मेरे साथ बोलने का और फिर लिखने का अभ्यास करें। पहले बोलें और अपनी पुस्तक में अपनी एक डायरी लेकर के, एक नई किताब लेकर के उसमें प्रतिदिन श्रद्धापूर्वक इसको पूरा करें, इस पाठ्यक्रम को। देखिए, आप जो संस्कृत की जो प्रवेशिका है उसमें आप कितने सहजता से, सरलता से प्रवेश करेंगे, आपको समझ में आना जाएगा। संस्कृत का पूरा जो मूलाधार है वह पुरुषः कथयति एकतः एषा सीता सा संध्या। सम्यक्, एषा सीता सा संध्या। या पार्श्वे अस्ति तस्याः कृते एषा, या दूरी भवति तस्याः कृते सा, तर्हि एषा सा। अनयोः शब्दयोः अभ्यासः। द्वितीयं चित्रं दृष्ट्वा प्रथमं सर्वे वदन्तु एषा बालिका। अहं पृच्छामि एषा का? एषा बालिका। सा का? सा वृद्धा। सा का? सा वृद्धा। एषा नलिनी। सा सावित्री। अहं पृच्छामि एषा का? एषा नलिनी। परन्तु सा का? सा सावित्री। तर्हि अस्मिन् चित्रे द्वयोः शब्दयोः एषा सा, अनयोः शब्दयोः अभ्यासः। पुनः अग्रे चलामः वयं। पश्यतु अत्र भवन्तः सर्वे पुरुषः पुनः कथयति, मध्यपुरुषः अस्ति। पुनः अहं कथयामि एषः सः, एषा सा। अस्मिन् इदानीं सम्प्रति नपुंसकलिङ्ग शब्दाभ्यासः। पुस्तकं, गृहं, छत्रं, फलं, पुष्पं, कृष्णफलकं। कृष्णफलकम् इति काला बोर्ड, इसे कहते हैं ब्लैक बोर्ड। इदानीं तु श्वेतफलकं भवन्ति सर्वत्र। पुनः कृष्णमार्जनी, बोर्ड मार्कर पेन आ गए हैं, बोर्ड सफ़ेद हो गए हैं, अंतर आ गया है। चलामः अग्रे। पुरुषः किं कथयति? वदन्तु सर्वे एतत् पुस्तकम्। एतत् किमस्ति? एतत् पुस्तकम्। उदाहरणं, प्रथमं तु उदाहरणं। तद् गृहं। तत् किं? तद् गृहम्। अधुना इदानीं वदन्तु, सर्वे वदन्तु, द्वितीयं चित्रं दृष्ट्वा।
एतत् छत्रम्, एतत् किम्, एतत् छत्रम्, तत् फलम्, तत् किं, तत् फलम्। पुनः तृतीयं चित्रं दृष्ट्वा एतत् पुष्पम्, एतत् किम्, एतत् पुष्पम्, तत् किम्, तत् कृष्णफलकम्, तत् किमस्ति, तत् कृष्णफलकम्। सम्यक्। अस्मिन् चित्रे नपुंसकलिङ्ग मध्यमेन शब्दानाम् अभ्यासः, नपुंसकलिङ्गशब्दानाम् अभ्यासः, विशेषतः एतत् तत्, एतत् तत्। वयं पुनः यदि अनेन सह यदि संख्यावाचकशब्दानाम् अभ्यासः यदि तर्हि पुनः कथयामः वयं यत् एतत् एकं पुस्तकम्, तत् एकं गृहम्, एतत् एकं छत्रं, तत् एकं फलम्, एतत् एकं पुष्पं, तत् एकं कृष्णफलकम्। सम्यक्। अग्रे चलामः। सर्वे स्वपुस्तिकामध्ये लिखन्तु। अग्रे चलामः। वयम् उपनेत्रमपि एतत् उपनेत्रं, तत् दूरदर्शनम्, एतत् एकम् उपनेत्रं, तत् एकं दूरदर्शनम्, दूरदर्शनं टीवी। तर्हि प्रकोष्ठे एषः सः, एषा सा, एतत् तत्, पुनः कः का किम्, येषां शब्दानाम् अभ्यासः कृतवन्तः सर्वे। अग्रे चलामः। उदाहरणं दृष्ट्वा, चित्रं दृष्ट्वा लिखतु। लेखनाभ्यासः प्रथमं वदतु, पुनः लेखनाभ्यासः। प्रथम उदाहरणम् अस्ति, सा बालिका वा, प्रश्नवाचकः अस्ति। सा बालिका वा इति क्या, वह बालिका है क्या, वह बालिका है क्या, वह बालिका है। तो उत्तर में हम बोलते हैं आम, आम सा बालिका। वा आने पर प्रश्नवाचक बन जाता है, ध्यान रखिए। सा बालिका वा, क्या वो बालिका है। ये प्रथम। चित्रं दृष्ट्वा द्वितीयवाक्यं, प्रथम वदतु पुनः लिखतु। प्रथम वदतु मया सह, सः बालकः वा, सः बालकः वा, आम सः बालकः। सम्यक। क्या वो बालक है, हाँ वह बालक है। सः बालकः वा, आम सः बालकः। पुनः तृतीयचित्रं दृष्ट्वा, तद्द्वारं वा, तद्द्वारं वा, आम तद्द्वारं। हाँ। चतुर्थचित्रं, सः सैनिकः वा, आम सः सैनिकः। पंचमचित्रं, सा युवती वा, आम सा युवती। पुनः षष्ठचित्रं, तत् चित्रं वा, आम तत् चित्रम्। एवं यहाँ पर इस चित्र में, इस फलक में आपको क्या, हाँ इसका अभ्यास है। यदि पुल्लिंग है सह, स्त्रीलिंग है सा और नपुंसकलिंग है तो तत्। क्या वह बालक बालिका है, द्वार है, तो विविध लिंगों का प्रयोग करते हुए आम, हाँ के लिए आम, आम सा बालिका, हाँ वह बालिका है। तो ये अभ्यास है। इन शब्दों को भी याद करते जाएं
अपनी पेटिका पे, अपनी मंजूषा में इनको डालते जाएं। देखें आगे लगातार इस प्रकार के अभ्यास से आप संस्कृत में धारा प्रवाह बोल पाएंगे। पुनः अग्रे चलामः वयं कोष्टकस्य सहाय्येन, कोष्टकसहाय्येन वाक्यनिर्माणं करिष्यामः। अत्र पश्यन्तु सर्वे, प्रथमपङ्क्ति उदाहरणरूपेण अस्ति। निर्मला बालिका युवती, रोहिणी वैद्या विद्यार्थिनी, महेशः विद्यार्थी वैद्यः। एवं एतस्य कोष्टकस्य साहाय्येन वाक्यानि लिखतु। प्रथमं तु वयम् अभ्यासः करिष्यामः। निर्मला बालिका वा? तर्हि उत्तर किमस्ति? आम्, निर्मला बालिका। सा युवती न। एवं पूर्णवाक्यः, पूर्णवाक्यः कथं भविष्यति? निर्मला बालिका वा? क्या निर्मला बालिका है? तो उत्तर आया हाँ, निर्मला बालिका है, वह युवती नहीं है, सा युवती ही न। एवं तो सही और गलत का निशान देख करके हमें हाँ और ना में उत्तर देना है। पहले मौखिक फिर लिखित। मौखिक बोलेंगे, लिखित अपनी डायरी में लिखेंगे। इसको देख करके लिखेंगे, अपनी पुस्तक भर जानी चाहिए आपकी। तब ये संस्कृत संभाषण का मेरा यह उपक्रम है, मेरा यह परिश्रम है कहें आप, वो सार्थक सफल होगा। द्वितीय पंक्ति भी उदाहरण स्वरूपा है। रोहिणी वैद्या वा, वा इति क्या है? रोहिणी वैद्या वा? न न, नहीं नहीं, रोहिणी विद्या न, सा विद्यार्थिनी, सा छात्रा। रोहिणी क्या वैद्या है, डॉक्टर है? नहीं, रोहिणी का अस्ति? रोहिणी विद्यार्थिनी अस्ति। निर्मला बालिका है, वह युवती नहीं है। इसी प्रकार रोहिणी वैद्या नहीं है, वह विद्यार्थिनी है। अब समझ में आ गया आपको? सही गलत देख करके हम वाक्य बनाएंगे। तीसरा वाक्य आप बोलेंगे, तृतीय वाक्य। तृतीय, महेशः विद्यार्थी। महेशः विद्यार्थी वा? उत्तरं वदतु। महेशः विद्यार्थी वा? आम्, विद्यार्थी। आम्, महेशः विद्यार्थी। सः वैद्यः न। एवं हाँ, महेश विद्यार्थी है, वह वैद्य नहीं है। ठीक है ना? इस प्रकार देखिए। चौथा वाक्य बोले मेरे साथ। अनन्तः शिक्षकः वा? अनन्तः शिक्षकः वा? वदतु। आम्, अनन्तः शिक्षकः। सः लिपिकारः न। अनन्तः तु शिक्षकः अस्ति, लिपिकारः नास्ति। एवं पञ्चमवाक्य। देवदत्तः न्यायवादी वा? देवदत्तः न्यायवादी वा? न, देवदत्तः न्यायवादी न। नहीं नहीं, देवदत्तः न्यायवादी न। सः उट्टङ्ककः, वह उट्टंकक है, टंकन करने वाला टाइपिस्ट है ना। अंतिम अंतिम देखिए, छठा। नागराजः चित्रकारः वा? क्या नागराज चित्रकार है? नागराजः चित्रकारः वा? न न न, नागराजः चित्रकारः न न। सः आरक्षकः। नागराज क्या है? चौकीदार है, आरक्षक है। सम्यक्। जब यदा संस्कृत संभाषणं कुर्मः तर्हि हिंदी आङ्ग्लभाषा पूर्णनिषिद्धः। कस्यापि शब्दस्य प्रयोगः नैव करिष्यामः वयं, परन्तु
ये प्रथम प्रवेशकाः सन्ति अथवा नवीनछात्राः सन्ति, तेषां कृते सरलरूपेण अहं वदिष्यामि। एवं भवन्तः सर्वे स्वपुस्तिकां मध्ये लिखन्तु, प्रथमं प्राक् वदन्तु, पुनः लिखन्तु, अग्रे चलामः। सर्वे पश्यन्तु अत्र लिङ्गपरिचय पुल्लिङ्ग शब्दस्य कृते रामः, ग्रन्थः, श्लोकः, दर्पणः, दण्डदीपः, गजः। शब्दः, या शब्दः स्त्रीलिङ्गे सीता, घटी, बालिका, लता, सञ्चिका, लेखनी। नपुंसकलिङ्ग पुस्तकं, पुष्पं, वस्त्रं, गृहं, चित्रं, पत्रं। सम्यक? यही संस्कृत की भाषा की सबसे बड़ा वैभव है, शब्दानुशासनम। यदि ये आ गया तो हम चल पड़ेंगे। ये पहला स्पीड ब्रेकर है, ध्यान रखें। ये सबसे धीरे धीरे शनै ग्रंथा शनै पंथा शनै पर्वत लंघनम। रामः पुल्लिंग, पुल्लिंग शब्दतः पूर्व रामः, पुल्लिंग शब्दतः पूर्व सः इति एव पूर्व वक्तव्यं, पुनः लेखनीयं। सः रामः, सा सीता, तत् पुस्तकं। सम्यक? वह राम है, वह सीता है, वह पुस्तक है। हो गया पहला। अब हम बोलेंगे, बोले सभी। सः ग्रंथः, सा घटी, तत् पुष्पम। प्रतिवाक्य। सः श्लोकः, सा बालिका, तत् वस्त्रम। सम्यक? वह श्लोक है, वह बालिका है, वह वस्त्र है। तृतीय वाक्य। सः दर्पणः, सा लता, तत् गृहम्। सः दण्डदीपः, दण्डदीप इति दण्डदीप, लंबी लाइट आती है, ट्यूबलाइट को दण्डदीप कहते हैं संस्कृत में, दण्डदीपः। तो इनको याद करते जाएं, आप लिखते जाएं, दण्डदीपः। सा संचिका, तच्चित्रम। सः गजः, सा लेखनी, तत्पत्रम। लेखनी थी पेन, पत्रम, तत्पत्रम। सम्यक? पुल्लिंग शब्दतः पूर्वं सः, स्त्रीलिंग शब्दतः पूर्वं सा, पुनः नपुंसकलिंग शब्दस्य पूर्वं तत् इत्येव लेखनीयम्। यदि दूरे भवति, यदि पार्श्वे अस्ति तर्हि एषः रामः, एषा सीता, एतत् पुस्तकम्, एषः ग्रन्थः, एषा घटी, एतत् पुष्पम्, एषः श्लोकः, एषा बालिका, एतत् वस्त्रम्, एषः दर्पणः, एषा लता, एतत् गृहम्, एषः दण्डदीपः, एषा सञ्चिका, एतत् चित्रम्, एषः गजः, एषा लेखनी, एतत् पत्रम्। एवं अभ्यासः करणीयम्। अस्मिन् प्रकोष्ठे सर्वे भवन्तः लिखन्तु स्वपुस्तिकां मध्ये। यूट्यूब वीडियो पॉज कृत्वा, रोक करके, रुद्धुं सर्वे लिखन्तु। रिक्तस्थलानि एषः, एषा, एतत्। प्रश्नमपि कर्तुं शक्नुमः। एषः कः? एषः रामः। एषा का? एषा सीता। एतत् किम्? एतत् पुस्तकं। तर्हि 18 वाक्यानि सन्ति। कति वाक्यानि सन्ति अत्र? वाक्यानि ते
प्रकोष्ठं दृष्ट्वा लिखन्तु सर्वे, वदन्तु सर्वे, एषः कः, एषा का, एतत् किम्। सम्यक्। तर्हि अस्य प्रश्नस्य उत्तरम् अनेन माध्यमेन दातुं शक्नुमः वयम्। अग्रे चलामः। चित्रं दृष्ट्वा शब्दपरिचयं कुर्मः वयं। पुष्पाधानी, एषा पुष्पाधानी। पुष्पाधानी इति गुलदस्ता। देखिए, इसको पॉट कहते हैं हम अंग्रेजी में, आंग्ल भाषा। एषा पुष्पाधानी, एषा दूरवाणी, एषः दर्पणः, एषः पादत्राणम्। एतत् किम्? एतत् किम्? एतत् पादत्राणम्। एषः कः? एषः दर्पणः। एषा का? एषा दूरवाणी। एषा का? एषा पुष्पाधानी। पुनः एतत् किम्? पादशोधकं। पादशोधकमिति डोरमैट, पैर को पोंछने वाला, पवित्र करने वाला, संशोधित करने वाला। पादशोधकम्। एतत् किमस्ति? एतत् पादशोधकम्। एषः कः? एषः मञ्चः अथवा पर्यङ्कः, पलङ्क। एतत् किम्? एतत् कङ्कतं, कङ्घी, कङ्घा। एषा का? एषा जवनिका, जवनिका इति पर्दा। पुनः चित्रं दृष्ट्वा एषा का? मानपेटिका। एषा मानपेटिका अस्ति, अटैची इति। एषा का? एषा निधानिका। सम्प्रति वार्ड्रोब् इति वयं वार्ड्रोब् इति कथयामः वयं। निधानिका, विभिन्नवस्तूनि अत्र स्थापयामः वयं। देखिए अग्रे दण्डदीपः। एषः कः? पुल्लिङ्ग शब्दः अस्ति, तर्हि एषः दण्डदीपः। पुनः एषा का? स्त्रीलिङ्ग शब्दः अस्ति न, द्विचक्रिका, द्विपथगामिनी द्विचक्रिका अस्ति। एषा द्विचक्रिका। सम्यक्। अग्रे चलामः। पुनः पुल्लिङ्ग शब्दः आगच्छति। एषः कः? करदीपः। करदीपः हस्ते, हस्ते भवति, अतः करदीपः। टार्च। एषः कः अस्ति? एषः करदीपः। एषः कः? एषः मण्डपः। एतत् किम्? एतत् भावचित्रं। पुनः एतत् किं? सीवनयन्त्रं, सिलाई मशीन्, सीवनयन्त्रं। पुनः अग्रे चलामः। एषा का? सम्मार्जनी। एषा सम्मार्जनी अस्ति। एषा पाञ्चालिका। एषा का? पाञ्चालिका, बालिका। एषः मापदण्डः, स्केल् इति। एतत् उपनेत्रम्। एतत् किमस्ति? उपनेत्रम्। अत्र त्रुटिम् आगच्छति। अहं पुनः आगच्छामि। अत्र सम्मार्जनीं पुनः PDF फैल् अस्ति। सामान्य स्पर्शेन अग्रपृष्ठाः आगतः, अतः अहं कथयामि। सम्यक् अभ्यासः करिष्यामः क्रमशः। पाठ्यक्रमस्य पुस्तकः संस्कृतसम्भाषणस्य बहु उत्तमं पुस्तकमस्ति। अत्र क्रमशः वयं प्रतिदिनं अर्धहोरात्मकं पाठ्यक्रमं पाठयिष्यामि अहं। भवन्तः श्रद्धापूर्वकं वदन्तु, लिखन्तु। भवन्तः सर्वे निश्चितरूपेण धाराप्रवाहसंस्कृत अभ्यासः
भविष्यति, नास्ति अत्र कापि शङ्का। चलामः अग्रे। अत्र दण्डदीपः, मण्डपः, भावचित्रं, कर्तरी। एषा का? एषा कर्तरी। एषा का? एषा माला। स्त्रीलिङ्गशब्दः भवति, अत्र अस्ति। एतत् किं? क्षूरपत्रं। क्षूरपत्रमिति पत्ते। वातायनम्। एतत् किमस्ति? एतत् वातायनमस्ति। पश्यन्तु सर्वे। शब्दपरिचय, लिङ्गपरिचय। संस्कृते शब्दपरिचय, लिङ्गपरिचयस्य बहु आवश्यकता अस्ति। यतोहि लिङ्गज्ञानं विना वर्तनी भवति। ये रीट्-परीक्षायाः सज्जा करोति, कुर्वन्ति, ये वेदविद्यापीठे संस्कृतशिक्षणस्य अध्ययनं कुर्वन्ति, ये विद्यालये महाविद्यालये संस्कृतं पठन्ति, तेषां सर्वेषां कृते बहु आवश्यकमस्ति महामुनिपाणिनि लिङ्गानुशासनम् अस्य महान् ग्रन्थस्य निर्माणं कृतवन्तः। चित्रं दृष्ट्वा अस्ति नास्ति इति शब्दस्य अभ्यासः अद्य प्रथमदिवसस्य अन्तिमफलकः चित्रमस्ति। अस्ति नास्ति, अस्ति नास्ति, अस्य प्रयोगः, द्वयोः शब्दयोः अभ्यासः कुर्मः वयं। चित्रं दृष्ट्वा वदतु, प्रथमं वदतु, पुनः लिखतु। सर्वे लिखन्तु। पुस्तकम् अस्ति, दण्डदीपः चित्रे अस्ति अथवा नास्ति? नास्ति। यदि दृश्यते तर्हि अस्ति, न दृश्यते तर्हि नास्ति। अतः अस्ति नास्ति शब्दयोः अनयोः प्रयोगः। घटी, घटी अस्ति। पुष्पं, पुष्पमस्ति नास्ति, पुष्पं नास्ति। उपनेत्रं दृश्यते अत्र अस्मिन् चित्रे? नहीं, उपनेत्रं नास्ति। आकाशवाणी, आकाशवाणी अस्ति? आकाशवाणी अस्ति। रेडियो। लेखनी, लेखनी अस्ति न अत्र? लेखनी अस्ति। पेटिका अस्ति। पत्रिका नास्ति, पत्रिका नास्ति। पुस्तिका अस्ति, पुस्तकमस्ति लेकिन पत्रिका नास्ति। फलम् अस्ति। सम्यक्। तर्हि अस्मिन् चित्रे अस्ति नास्ति अनयोः शब्दयोः प्रयोगः। एवं वयं प्रतिदिनं संस्कृतसम्भाषणस्य अभ्यासं कुर्मः। श्रद्धापूर्वकं वदन्तु, लिखन्तु सर्वे। सम्भाषणानन्तरम् अहं छन्दाभ्यासः कारयिष्यामि अहं। तर्हि प्रतिदिनं वदन्तु, लिखन्तु, एवं संस्कृताभ्यासः भविष्यति। धाराप्रवाहः संस्कृत वाचनस्य उच्चारणस्य आवश्यकता अस्ति, पुनः लेखनस्य आवश्यकता अस्ति। आज पहले दिन इतना ही। धन्यवाद। आप निरंतर इसका अभ्यास करते रहें, निश्चित संस्कृत में गति बनेगी। जयतु भारतम, जयतु संस्कृतम। नमो नमः।